इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्य वार्ताः। संयुक्त सम्मेलनस्य कृते राष्ट्रपतेः अभिभाषणस्योपरि धन्यवाद प्रस्तावे संसदः उभयोः सदनयोः चर्चा प्रचलति। विदेश मंत्री एस जयशंकरः कांग्रेस नेतुः राहुल गान्धिनः अमेरिका यात्रायाः विषये मिथ्याचारः कृतः इति आरोपम् अकरोत्। दिल्ली विधानसभा निर्वाचनस्य प्रचारः समाप्तः अभवत्। उत्तर सीरिया नगरस्य बहिः स्थिते कार विस्फोटके न्यूनातिन्यूनं 19 जनाः मृताः। भारतीय अमेरिकीय गायिका चन्द्रिका टंडन इत्येषा स्वस्य गीतसङ्कलन त्रिवेणी इत्यस्यै सर्वश्रेष्ठं न्यू एज एम्बियंट इति वर्गे ग्रैमी पुरस्कारं प्राप्तवती। अपि च 38तमायां राष्ट्रिय क्रीडायां कर्णाटकस्य 15 वर्षीयः जोनाथन गोविन एंटोनी इत्येषः पुरुषाणां 10 मीटर एयर पिस्टल इत्यस्यां स्पर्धायां स्वर्णपदकं विजितवान्। अथ वार्ताः विस्तरेण। लोकसभायां संसदः संयुक्त सदनयोः राष्ट्रपतेः अभिभाषणस्योपरि धन्यवाद प्रस्तावे चर्चा प्रचलति। चर्चायां प्रवदन् विपक्षस्य नेता कांग्रेस सांसदः च राहुल गान्धी उक्तवान् यत् राष्ट्रपतेः भाषणं पूर्ववर्षाणां सदृशः एव आसीदिति। श्री गान्धी अवदत् यत् निवृत्तेः समस्या अद्यापि वर्तते। देशः अग्रे वर्धमानः अस्ति, तथापि समस्यायाः निवारणे सर्वकारः असफलः अभवत्। सः उल्लेखितवान् यत् सर्वकारस्य प्रमुखः कार्यक्रमः मेक इन इंडिया अवधारणात्मकरूपेण उत्तमः विचारः आसीत्, परन्तु सर्वकारः तस्य प्रभाविरूपेण कार्यान्वयने असफलः अभवत्। इतः पूर्वं प्रस्तावम् अंगीकृत्य भाजपेति दलस्य रामवीर सिंह विधूड़ी नरेन्द्र मोदिनः नेतृत्वे सर्वकारेण कृतानि कार्याणि जनकल्याणयोजनाश्च सूचीबद्धं कृतवान्। विदेशमन्त्रिणा डॉक्टर सुब्रह्मण्यम जयशंकरेण अद्य विपक्षस्य नेतरि कांग्रेस सांसदे राहुल गान्धी इत्यस्मिन् गतवर्षस्य दिसम्बर मासे अमेरिका यात्रावधौ सचेष्टतया मिथ्याभाषणस्य आरोपः आरोपितः। सामाजिक संचारतन्त्रे सम्मुल्लिखिते एकस्मिन् सन्देशे डॉक्टर जयशंकरेण प्रोक्तं यत् बाइडन प्रशासनस्य विदेश मन्त्रिणा राष्ट्रिय सुरक्षा परामर्शदेन च सह मेलनावधौ तेन एकस्योपवेशनस्यापि अध्याक्षं निर्वोढमासीत्। विदेशमन्त्रिणा सबलं प्रतिपादितं यत् कस्मिन्नपि स्तरे प्रधानमन्त्रिणः निमन्त्रण विषयिका चर्चा न जातेति। तेनोक्तं यत् सम्भवतया श्री राहुलः मिथ्यायाः उद्देश्यं राजनीतिकं स्यात्, परं सः परराष्ट्रं गत्वा स्वराष्ट्रं क्षतिं प्रापयति। निर्वाचनायोगेन मतदान दिवसावसरे प्रातः 7 वादनतः सान्ध्यायां सार्ध-6 यावत् दिल्ली विधानसभा निर्वाचनस्य तमिलनाडुत्तरप्रदेशयोश्च एकैकस्योपनिर्वाचनस्य विषये दूरदर्शनादिषु प्रसारमाध्यमेषु एक्जिट पोलाक्ष्य सर्वेक्षणेषु प्रतिबन्धो घोषितः। एकस्याम् अधिसूचनायां निर्वाचनायोगेन आदेशोऽयं प्रदत्तः। प्रतिबन्धोऽयं मतदानसमापनात् प्राक् 48 होरासु जनमत सर्वेक्षणेषु सर्वेक्षणस्य परिणामेषु च प्रवर्तितो भविष्यति। दिल्ली विधानसभायाः निर्वाचनानि अस्य मासस्य 5 दिनाङ्के भविता, परिणामाश्च 8 दिनाङ्के घोषयिष्यन्ते। भारतीयान्तरिक्ष अनुसन्धान संघटनेन घोषितं यत् ह्यः तस्य प्रचालनोपग्रहे NVS-2 इत्यस्मिन् आभियान्त्रिक असमीचीनता समागतास्ति। तस्मिन् परिष्कारोपक्रमः प्रचलति। ध्यातव्यमस्ति यत् कर्णाटकस्य हसन इत्यतः अन्येन उपग्रहयानेन निरीक्षणं विधीयते। देहल्यां विधानसभा निर्वाचनाय प्रचाराभियानं समाप्तम्। राजनीतिकदलानां वरिष्ठाः नेतारः मतदातॄन् आकर्षयितुं किमपि अवशिष्टं न त्यक्तं प्रायः।
आहत्य अस्मिन् नैर्वाचनिक समराङ्गणे 69 प्रत्याशिनः भाग्यं परीक्षन्तः सन्ति। 70 सदस्ययुतायै दिल्ली विधानसभायै बुधवासरे मतदानं भविष्यति। मतगणना च 8 दिनाङ्के भविष्यति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रयागराजतः महाकुंभ वार्ताः प्रस्तौति कृष्णप्रसादोपाध्यायः। भगवतीं वाग्देवीं सरस्वतीं ध्यात्वा कल्पवासिभिः पवित्रे त्रिवेणी क्षेत्रे कृतं वसंत पंचम्याः पुण्यामृतस्नानं मन्यते यत् दिवसेऽस्मिन् संगमस्नानस्य विशिष्टं माहात्म्यं वर्तते। पौराणिक मान्यता वर्तते यत् प्रयागराजस्य त्रिवेणीति संगमस्थले एव भगवत्याः पराम्बायाः जगदम्बायाः सरस्वत्याः निवासम् अस्तीति। महाकुंभ पर्वणि संगमतटप्रदेशे 10 लक्षाधिकाः कल्पवासिनः व्रतमाचरन्तः सन्ति। अद्य प्रातः ब्रह्म मुहूर्तादेव अखाडाख्यैः संत समूहैः परम्परानुसारं दिव्य शोभायात्रादिभिः समम् अमृतस्नानम् आचरितम्। तदनन्तरं कल्पवासिभिः सह लक्षशः श्रद्धालवः पुण्यस्नानम् अकुर्वन्। मध्याह्ने 12 यावत् 25 लक्षाधिकाः श्रद्धालवः अमृतस्नानं कृतवन्तः। इदं महाकुंभस्य तृतीयम् अमृतस्नानं वर्तते, यच्च सातत्येन सश्रद्धया च आचर्यते। अद्य प्रातः कालिकायां गंगादेव्याः आरार्तिक्यामपि लक्षशः श्रद्धालवः भागं गृहीतवन्तः। प्रथमे अमृतस्नाने सर्वाधिकतया 36 कोटितोऽधिकाः श्रद्धालवः दिव्यस्नानं कृतवन्तः, यद्धि एकं कीर्तिमदस्ति। द्वितीयम् अमृतस्नानं मौनी अमावास्यायाः आसीत्। चतुर्थम् अमृतस्नानं च भविष्यति फरवरी मासस्य 26 दिनाङ्के शिवरात्र्यावसरे। संस्कृत वार्ता कक्षतः कृष्णप्रसादः। अस्य वर्षस्य 67तमः ग्रैमीति पुरस्काराणां प्रदानोत्सवः कार्यक्रमः ह्यः लॉस एंजेलिस इत्यत्र समायोजितः। चन्द्रिका टंडन इत्यनया त्रिवेणी इत्याख्ये गीतसञ्चिकायै ग्रैमी पुरस्कारो विजितः। अस्यां सञ्चिकायां वंशी वाद्ययन्त्रेण सह सुमधुर वैदिक मन्त्राणाम् उच्चारणम् अपि अस्ति। जयोऽयं गीतसम्बद्धेभ्यः भारतीयेभ्यः रोमाञ्चकरः आसीत्। अवसरेऽस्मिन् चन्द्रिकायै भारतीय प्रधानमन्त्रिणा नरेन्द्र मोदिनापि वर्धापनानि प्रदत्तानि। एकस्मिन् सामाजिक सञ्चार तन्त्रजाले लिखिते सन्देशे श्रीमोदिना भणितं यत् भारतीय संस्कृतिम् उपलब्धिं च प्रति सुश्री टण्डनवर्यायाः उत्साहः प्रशंसनीयः। तेन तस्यै नैकेभ्यः जनेभ्यः प्रेरणाप्रदायिनीत्यपि उक्तम्। सीरिया देशस्य बाह्योत्तरीय क्षेत्रे अद्य एकस्मिन् कारयाने विस्फोटो अजायत्। समागतान्तिमसूचनानुसारि साम्प्रतं यावत् 19 जनाः मृताः, 15 अन्ये जनाः व्रणिताः सन्ति, येषु केचन अतिगभीरमयां स्थितौ वर्तन्ते। उत्तराखण्ड राष्ट्रिय क्रीडासु कर्णाटकस्य 15 वर्षीयः जोनाथन गेविन एंटोनी क्रीडकः पुरुषाणां 10 मीटर एयर पिस्टल इति स्पर्धायां स्वर्णपदकं विजितवान्। रवीन्द्र सिंहः रजतपदकं, गुरप्रीत सिंहश्च कांस्यपदकं समर्जितवान्। भारतीय क्रिकेट नियन्त्रण मण्डलेन मलेशिया देशस्य वायुमास ओवलिन इत्यत्र क्रमशः द्वितीयं वारं आईसीसी अंडर 19 इति महिलानां 20-20 विश्वचषक विजयानन्तरं भारतीय दल सदस्येभ्यः 5 कोटिरूप्यकाणां पुरस्कारस्य घोषणा कृता इति वार्ताः।